प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अब आप सब लोग अपने दाहिने हाथ की हथेली पर जल लेंगे आचमन के लिए। मंत्र के पश्चात इस जल को आप पिएंगे। ॐ अमृतोपस्तरणमसि स्वाहा। दूसरी बार जल लेंगे। ॐ अमृतापिधानमसि स्वाहा। एक बार और। ॐ सत्यं यशः श्रीर्मयि श्रीश्रतां स्वाहा। हाथ धो लें। इसके बाद आप अपने बाएं हाथ की हथेली पर थोड़ा जल लीजिए। आचमन के पश्चात अंग स्पर्श, दाहिने हाथ के बीच की दो उंगलियों से जल को छूते हुए शरीर के अंगों को स्पर्श करना है। भगवान से प्रार्थना करनी है कि हमारा शरीर स्वस्थ रहे, निरोग रहे। इस भावना के साथ अंगों का स्पर्श करें, पहले दाएं फिर बाएं, राइट टू लेफ्ट मेरी नकल कर सकेंगे। पहले मुख को, ओम वाङ्महासेस्तु, नासिका को, ओम नसोर्मे प्राणोस्तु, आँखों को, ओम अक्षणोर्मे चक्षुरस्तु, कानों को, ओम कर्णयोर्मे श्रोत्रमस्तु, बाहों को, ओम बाहुर्मे बलमस्तु, घुटनों को, ओम उर्वोर्म ओजोस्तु, ओम अरिष्टानि मेंगानि तनुस्तन्वा मे सह सन्तु। हमारा संपूर्ण शरीर स्वस्थ तथा निरोग रहे, ऐसी आपने भगवान से प्रार्थना की। अब हम सब मिलकर ईश्वर की स्तुति प्रार्थना उपासना के वेद की 8 ऋचाओं का श्रद्धा पूर्वक पाठ करेंगे। इन मंत्रों का पाठ हम सामूहिक रूप से करेंगे, सब लोग मिलकर बोलेंगे, अर्थ सिर्फ सुनेंगे और ध्यान से सुनेंगे, एकाग्रता के साथ सुनेंगे। अथ ईश्वर स्तुति प्रार्थनोपासना मंत्राः। ओम विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। हे सकल जगत के उत्पत्तिकर्ता, समग्र ऐश्वर्य युक्त शुद्ध स्वरूप, सब सुखों के दाता परमेश्वर, आप कृपा करके हमारे संपूर्ण दुर्गुण, दुर्व्यसन और दुखों को दूर कर दीजिए, जो कल्याणकारक गुण, कर्म, स्वभाव और पदार्थ है, वह सब हमको प्राप्त कीजिए। ओम हिरण्यगर्भः समावर्तताग्रे भूतस्य जातः पतिरेकयासीत् स दाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम। जो स्वप्रकाश स्वरूप और जिसने प्रकाश करने हारे सूर्य चंद्रमादि पदार्थ उत्पन्न करके धारण किए हैं, जो उत्पन्न हुए संपूर्ण जगत का प्रसिद्ध स्वामी एक ही चेतन स्वरूप था, जो सब जगत के उत्पन्न होने से पूर्व वर्तमान था, सो इस भूमि और सूर्य आदि को धारण कर रहा है। हम लोग उस सुख स्वरूप शुद्ध परमात्मा के लिए ग्रहण करने योग्य योगाभ्यास और अति प्रेम से विशेष भक्ति किया करें। ओम य आत्मदा बलदायस्य विश्व उपासते प्रशिषं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम। जो आत्मज्ञान का दाता, शरीर, आत्मा और समाज के बल का देने हारा, जिसकी सब विद्वान लोग उपासना करते हैं और जिसका प्रत्यक्ष सत्य स्वरूप शासन, न्याय, अर्थात शिक्षा को मानते हैं, जिसका आश्रय ही मोक्ष सुखदायक है, जिसका न मानना अर्थात भक्ति न करना ही मृत्यु आदि दुख का हेतु है, हम लोग उस सुख स्वरूप सकल ज्ञान के देने हारे परमात्मा की प्राप्ति के लिए आत्मा और अंतःकरण से भक्ति अर्थात उसी की आज्ञा पालन करने में तत्पर रहें। ओम यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे यस्य द्विपदश्चतुष्पदः तस्मै देवाय हविषा विधेम। जो प्राण वाले और अप्राणी रूप जगत का अपने अनंत महिमा से एक ही विराजमान राजा है, जो इस मनुष्य आदि और गौ आदि प्राणियों के शरीर की रचना करता है, हम लोग उस सुख स्वरूप सकल ऐश्वर्य के देने हारे परमात्मा के लिए अपनी सकल उत्तम सामग्री से विशेष भक्ति किया करें। ओम ये नद्यौरुग्रा पृथिवी च दृढ़ा येन स्वस्थभितं येन नाकः यो अन्तरिक्षे रजसो विमानः तस्मै देवाय हविषा विधेम। जिस परमात्मा ने तीक्ष्ण स्वभाव वाले सूर्य आदि और भूमि को धारण, जिस जगदीश्वर ने सुख को धारण और जिस ईश्वर ने दुख रहित मोक्ष को धारण किया है, जो आकाश में सब लोक लोकांतरों को विशेष मान युक्त अर्थात जैसे आकाश में पक्षी उड़ते हैं वैसे सब लोकों का निर्माण करता और भ्रमण कराता है, हम लोग उस सुखदायक कामना करने के योग्य परब्रह्म की प्राप्ति के लिए सब सामर्थ्य से विशेष भक्ति किया करें। ओम प्रजापते नत्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तनो अस्तु वयं स्याम पतयोरयीणाम्। हे सब प्रजा के स्वामी परमात्मन, आपसे भिन्न दूसरा कोई उन इन सब उत्पन्न हुए जड़ चेतनादिकों को नहीं तिरस्कार करता है, अर्थात आप सर्वोपरि हैं। जिस जिस पदार्थ की कामना वाले हम लोग आपका आश्रय लेवें और वांछा करें, वह सब कामनाएं हमारी सिद्ध होवें, जिससे कि हम लोग धन ऐश्वर्यों के स्वामी होवें। ओम स नो बन्धुर्जनिता स विधाता धामानि वेद भुवनानि विश्वा यत्र देवा अमृतमानशानास्तृतीये धामन्नध्यैरयन्त। हे मनुष्यों, वह परमात्मा अपने लोगों का भ्राता के समान सुखदायक, सकल जगत का उत्पादक, वह सब कामों का पूर्ण करने हारा, संपूर्ण लोकमात्र नाम स्थान जन्मों को जानता है और जिस सांसारिक सुख दुख से रहित नित्यानंद युक्त मोक्ष स्वरूप धारण करने हारे परमात्मा में मोक्ष को प्राप्त होके विद्वान लोग स्वेच्छा पूर्वक विचरते हैं, वही परमात्मा अपना गुरु, आचार्य, राजा और न्यायाधीश है। अपने लोग मिलके सदा उसकी भक्ति किया करें। ओम अग्निनय सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम। हे स्वप्रकाश ज्ञान स्वरूप, सब जगत के प्रकाश करने हारे सकल सुखदाता परमेश्वर, आप जिससे संपूर्ण विद्या युक्त हैं, कृपा करके हम लोगों को विज्ञान व राज्य आदि ऐश्वर्य की प्राप्ति के लिए अच्छे धर्मयुक्त आप्त लोगों के मार्ग से संपूर्ण प्रज्ञान और उत्तम कर्म प्राप्त कराइए और हमसे कुटिलता युक्त पाप रूप कर्म को दूर कर दीजिए, इस कारण हम लोग आपकी बहुत प्रकार की स्तुति रूप नम्रता पूर्वक प्रशंसा सदा किया करें और सर्वदा आनंद में रहें। इतीश्वर स्तुति प्रार्थनोपासना मंत्राः। आप अब दीप जलाएंगे। ओम भूर्भुवः स्वाहा। कपूर वाले चम्मच को हाथ में पकड़ लें और मंत्र के पश्चात इसे दिए से जलाकर अग्नि में आधान करें। ओम भूर्भुवः स्वद्यौरेव भूम्ना पृथिवीव वरिम्णा तस्यास्ते पृथिवी देवयजनि पृष्ठे ग्निमन्नादमन्नाद्यायादधे। ॐ उद्बुध्यस्वाग्ने प्रतिजागृहे त्वमिष्टा पूर्ते संसृजेथामयं च अस्मिन् सदस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदता। अब आप समिधा दान के लिए एक समिधा हाथ में ले लीजिए और इसे मंत्र पाठ के बाद अग्नि में चढ़ाएंगे। ओम अयंत इद्म आत्मा जातवेदस्तेनेध्यस्व वर्धस्व चेद्ध वर्धय चास्मान् प्रजया पशुभिर्ब्रह्म वर्चसेन्नान्नाद्येन समेधया स्वाहा। इदं मन्ये जातवेदसे इदं नमः। ॐ समिधाग्निं दुवस्य दधृतैर्बोधयतातिथिम् आस्मिन् हव्या जुहोतन सुसमिद्धाय शोचिषे घृतं तीव्रं जुहोतन अग्नये जातवेदसे स्वाहा। इदम् अग्नये जातवेदसे इदं नमः। तन्त्वा समिद्भिरङ्गिरो घृतेन वर्धयामसि बृहच्छोचाय विष्ठय स्वाहा। इदम् अग्नये अङ्गिरसे इदं नमः। अब पंचघृता आहुति होगी। एक ही मंत्र को हम 5 बार पढ़ेंगे और आप घी की आहुति स्वाहा के साथ डालेंगे। ओम अयंत इद्म आत्मा जातवेदस्तेनेध्यस्व वर्धस्व चेद्ध वर्धय चास्मान् प्रजया पशुभिर्ब्रह्म वर्चसेन्नान्नाद्येन समेधय स्वाहा। इदम् अग्नये जातवेदसे इदं नमः। ॐ अयंत इद्म आत्मा जातवेदस्तेनेध्यस्व वर्धस्व चेद्ध वर्धय चास्मान् प्रजया पशुभिर्ब्रह्म वर्चसेन्नान्नाद्येन समेधय स्वाहा। इदम् अग्नये जातवेदसे इदं नमः। ॐ अयंत इद्म आत्मा जातवेदस्तेनेध्यस्व वर्धस्व चेद्ध वर्धय चास्मान् प्रजया पशुभिर्ब्रह्म वर्चसेन्नान्नाद्येन समेधय स्वाहा। इदम् अग्नये जातवेदसे इदं नमः। ॐ अयंत इद्म आत्मा जातवेदस्तेनेध्यस्व वर्धस्व चेद्ध वर्धय चास्मान् प्रजया पशुभिर्ब्रह्म वर्चसेन्नान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसे इदं नमः। ॐ अयंत इद्म आत्मा जातवेदस्तेनेध्यस्व वर्धस्व चेद्ध वर्धय चास्मान् प्रजया पशुभिर्ब्रह्म वर्चसेन्नान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसे इदं नमः। अब जल प्रोक्षण के लिए आप पूर्व दिशा में बैठे हैं, दाएं हाथ की हथेली पर जल ले लेंगे और दक्षिण से उत्तर की तरफ छिड़कें। ओम आदितेनुमन्यस्व। अब ये जल पश्चिम दिशा में दे दीजिए। अब आप दाहिने हाथ पर जल लीजिए और दक्षिण से उत्तर की तरफ छिड़केंगे। ओम अनुमतेनुमन्यस्व। अब जल उत्तर दिशा में लेंगे। ओम सरस्वत्यानुमन्यस्व। और पश्चिम से पूर्व की तरफ छिड़केंगे। ओम देव सविता प्रसुव यज्ञं प्रसुव यज्ञपतिं भगाय दिव्यो गन्धर्वः केतपुः केतन्नः पुनातु वाचस्पतिर्वाचन्नः स्वदतु। अब वेदी के चारों तरफ जल छिड़कना है। पूर्व से आरंभ करके उत्तर से दक्षिण की ओर, पूर्व से पश्चिम की ओर, दक्षिण से उत्तर की ओर तथा पश्चिम से पूर्व की ओर। अब घी की आहुति देंगे। ओम अग्नये स्वाहा। इदम् अग्नये नमः। ओम सोमाय स्वाहा। इदं सोमाय नमः। ओम प्रजापते स्वाहा। इदं प्रजापते नमः। ओम इंद्राय स्वाहा। इदं इंद्राय नमः। अब हम लोग दैनिक अग्निहोत्र की आहुति देंगे। आप घी की आहुति देंगे और बाकी सब लोग सामग्री की आहुति देंगे। तीन उंगलियों का उपयोग करते हुए स्वाहा के साथ सामग्री की आहुति देंगे। ओम सूर्यो ज्योतिर्ज्योति सूर्यः स्वाहा। ओम सूर्यो वचो ज्योतिर्वचः स्वाहा। ओम ज्योति सूर्यः सूर्यो ज्योति स्वाहा। ओम सजूर्देवेन सवित्रा सजूरुषसेन्द्रवत्यादुषाणः सूर्यो वेतु स्वाहा। ओम भूरग्नये प्राणाय स्वाहा। इदम् अग्नये प्राणाय इदं नमः। ओम भुवर्वायवे पानाय स्वाहा। इदं वायवे पानाय इदं नमः। ओम स्वरादित्याय व्यानाय स्वाहा। इदमादित्याय व्यानाय इदं नमः। ओम भूर्भुवः स्वरग्निवायवादितेभ्यः प्राणापान व्यानेभ्यः स्वाहा। इदम् अग्निवायवादितेभ्यः प्राणापान व्यानेभ्यः इदं नमः। ओम आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः स्वरूं स्वाहा। ओम यां मेधां देवगणाः पितरश्चोपासते तया मामद्य मेधयाग्ने मेधाविनं कुरु स्वाहा। ओम विश्वानि देव सवितदुरितानि परासुवा यद्भद्रं तन्नयासुव स्वाहा। ओम अग्नेनय सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मजूराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम स्वाहा। ओम अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा। ओम अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा। ओम स्वाहा। ओम सजूर्देवेन सवित्रा सजूरात्रेन्द्रवत्याजुषाणो अग्निर्वेतु स्वाहा। ओम भूरग्नये प्राणाय स्वाहा। ओम भुवर्वायवे पानाय स्वाहा। ओम स्वरादित्याय व्यानाय स्वाहा। ओम भूर्भुवः स्वरग्निवायवादितेभ्यः प्राणापान व्यानेभ्यः स्वाहा। ओम आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः स्वरूं स्वाहा। अब तक हम सबने जो आहुति दी उसे दैनिक अग्निहोत्र कहते हैं। अब हम बृहद यज्ञ करेंगे। कुछ देर सामग्री की आहुति नहीं देंगे। अब आप स्वाहा के साथ केवल घी की आहुति देंगे। ओम अग्नये स्वाहा। इदम् अग्नये नमः। ओम सोमाय स्वाहा। इदं सोमाय नमः। ओम प्रजापते स्वाहा। इदं प्रजापते नमः। ओम इंद्राय स्वाहा। इदं इंद्राय नमः। ओम भूरग्नये स्वाहा। इदम् इदमग्नये इदं नमः। ॐ भुवर्वायवे स्वाहा। इदं वायवे इदं नमः। ॐ स्वरादित्याय स्वाहा। इदमादित्याय इदं नमः। ॐ भूर्भुवः स्वरग्निवायवादितेभ्यः स्वाहा। इदम् अग्निवायवादितेभ्यः इदं नमः। अब आप स्विष्टकृत की आहुति देंगे, जिसमें घृत अथवा भात की आहुति दी जाती है, और आप परमात्मा से अपनी सद्कामनाओं की पूर्ति के लिए आहुति देंगे। ओम यस्य कर्मणोत्यरेरिजं यद्वान्योनमिहाकरम् अग्निष्टस्विष्टकृद्विद्यात् सर्वं स्विष्टं सूतं करोतु मे। अग्नये स्विष्टकृते सूतहुते सर्वप्रायश्चित्ताहुतीनां कामानां समर्धयित्रे सर्वान्न कामान् समर्धय स्वाहा। इदं अग्नये स्विष्टकृते नमः। ॐ स्वाहा। इदं प्रजापते इदं नमः। ये जो हम लोगों ने आहुति दी है इसे स्विष्टकृत आहुति कहते हैं। इसमें ऋषि दयानंद कहते हैं इसमें घृत अथवा भात की आहुति देवें। इसका बड़ा सुंदर भाव है, सुइष्टकृत। हम सब अपनी इच्छाओं को अच्छा बनाए। सु मने अच्छा, इष्ट मने चाहत, कृत मतलब इच्छाओं को अच्छा बनाना। यदि हमें सुखी रहना है, जीवन में खुशियां और प्रसन्नता प्राप्त करनी है, तो हमें अपनी इच्छाओं को अच्छा बना के रखना चाहिए। अब 4 घृत की आहुति पड़ेगी, जिसे पावमानी मंत्र कहते हैं। ओम भूर्भुवः स्वः अग्न आयुंषे पवस आसुवोर्जमिषञ्चना आरे बाधस्वदुचुनां स्वाहा। इदम् अग्नये पवमानाय नमः। ओम भूर्भुवः स्वः अग्निषे पवमानः पञ्चजन्यः पुरोहितः तमीमहे महागयं स्वाहा। इदम् अग्नये पवमानाय नमः। ॐ भूर्भुवः स्वः अग्ने पवस्व स्वास्मे वचसु वीर्यं दधद्रयि मयि पोषं स्वाहा। इदम् अग्नये पवमानाय नमः। ॐ भूर्भुवः स्वः प्रजापतेन त्वदेतान्यो विश्वाजातानि परिता बभूव यत्कामासे जुहुमस्तन्नो अस्तु वयं स्याम पतयो रयिणां स्वाहा। इदं प्रजापते इदं नमः। अब आगे के मंत्रों में आप लोग सामग्री की आहुति देंगे। आप घी की आहुति देंगे, इसे अष्टाज्याहुति कहते हैं। ओम त्वं नो अग्ने वरुणस्य विद्वान् देवस्य हेळो वयासि श्रेष्ठा यजिष्ठो वनितमाशोषुचानो विश्वाद्वेषांसि प्रमुमुग्ध्यस्मात् स्वाहा। इदम् अग्नि वरुणाभ्याम् इदं नमः। ॐ सत्वं नो अग्ने वमो भवोति नेदिष्ठो अस्या उषसो विष्टौ अवयक्ष्मनो वरुणं रराणो व्रीमृळीकं सुहवो न एधि स्वाहा। इदमग्निवरुणाभ्याम् इदं नमः। ॐ इमं मे वरुणसुदे हवमध्या च मृळया त्वामवसुराचके स्वाहा। इदं वरुणाय इदं नमः। ॐ तत्त्वायामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो हविर्भिः अहेळमानो वरुणे अबोध्युरुशंसमान आयुः प्रमोषे स्वाहा। इदं वरुणाय इदं नमः। ॐ एते शतं वरुणये सहस्रं यज्ञा पाशा विततामान्तः ते विनो अद्य सवितोत विष्णुर्विश्वे मुञ्चन्तु मरुतः स्वर्गाः स्वाहा। इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरुद्भ्यः स्वर्गेभ्य इदं नमः। ॐ अयाश्चाग्ने स्यानभिषस्तिपाश सत्यमित्वमयासि अयानो यज्ञं वहास्ययानो देहि भेषजं स्वाहा। इदम् अग्नये ऐसे इदं नमः। ॐ उदुत्तमं वरुणपाशमस्मदवाधमं विमध्यमं श्रद्धाय अथा वयमादित्यव्रते तवानागसु अदितये स्याम स्वाहा। इदं वरुणायादित्याय दिते च नमः। ॐ भवतन्नः समनसौ सचेतसा वरेपसौ मा यज्ञं हिंसिष्टं मा यज्ञपतिं जातवेदसौ शिवौ भवतमद्यनः स्वाहा। इदं जातवेदोभ्यां इदं नमः। अब हम लोग मिलकर गायत्री मंत्र की 5 आहुतियां देंगे। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृतात् स्वाहा। ॐ तच्चक्षुर्देवहितं पुरस्ताच्चक्षुरमुचरत् पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीना स्याम शरदः शतं भूयश्च शरदः शतम्।